पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलः श्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसली मधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलः श्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसली मधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलः श्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसली मधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलः श्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसली मधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलः श्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलः श्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलः श्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलः श्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसली मधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चिद्भयमस्ति कदाचन। भयं नास्ति कदाचन। ॐ नम इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलः श्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसली मधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चिद्भयमस्ति कदाचन। भयं नास्ति कदाचन। ॐ नम इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलः श्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसली मधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चिद्भयमस्ति कदाचन। भयं नास्ति कदाचन। ॐ नम इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलः श्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसली मधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन, भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसली मधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन, भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसली मधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन, भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसली मधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन, भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलः श्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसली मधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। भयं नास्ति कदाचन। ॐ नम इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलः श्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसली मधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। भयं नास्ति कदाचन। ॐ नम इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलः श्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसली मधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। भयं नास्ति कदाचन। ॐ नम इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलः श्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसली मधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान् ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन, भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन, भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन, भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन, भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्रीजाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्रीजाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्रीजाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन, भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन, भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन, भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन, भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्रीजाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्रीजाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्रीजाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन, भयं नास्ति कदाचन। ॐ नमः इति। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्की नीलजीमूतसन्निभः। इन्दीवरदलश्यामो माधवोर्ध्वं गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कसन्निभः। आग्नेय्याम् अरिविन्दाभो मुसलीमधुसूदनः। त्रिविक्रमा खड्गपाणी नैऋत्यां ज्वलनप्रभः। वायुव्यां वामनो वज्री तरुणादित्यदीप्तिमान्। ऐशान्यां पुण्डरीकाभा श्रीधरा पट्टसायुधः। विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशि मुद्गरी। हृत्पदे पद्मनाभो मे सहस्रार्कासमप्रभः। सर्वायुधा सर्वशक्ता सर्वज्ञः सर्वतोमुखः। इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः। स बाह्याभ्यन्तरं देहं व्याप्यादामोदरस्थितः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन, भयं नास्ति कदाचन। ॐ नमः इति।